ओमापोहिष्णोमयो भुवस्तानवूर्जे ददातना ओमहेरणाय चक्षसे यो वस्यवतमोरसस्तस्य भाजेते हनः उषितेरोमातरस्तस्मारङ्गमामवह यस्य क्षयाय जन्मधा ओमापो जनयदाचनः ओमापोहिष्णोमयो भुवस्तानवूर्जे ददातना आप्यायस्व समेतत विश्वतस्सोमवृष्टियं भवावाजस्य संगते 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 ततः शुद्धोदकम् आपोहिष्णोमयो भुवस्तानवूर्जे ददातना ओमहेरणाय चक्षसे यो वस्यवतमो ओमापोहिष्णोमयो भुवस्तानवूर्जे ददातना ओमहेरणाय चक्षसे यो वस्यवतमोरसस्तस्य भाजयते हनः उषितेरोमातरस्तस्मारङ्गमामवह यस्य क्षयाय जन्मधा ओमापो जनयदाचनः ओं ह्रीं सीता समय श्रीराम पास्यवातरुन्धराय नमः शुद्धोदकेन स्नापयामि दधिक्रावण्णाकारिष्णं जिष्णोरसस्य वाजिनः सुरभिनोमुखाकरतृण्मायिक्षुंशितार्जित दधिक्रावण्णाकारिष्णं जिष्णोरसस्य वाजिनः सुरभिनोमुखाकरतृण्मायिक्षुंशितार्जित दधिक्रावण्णाकारिष्णं जिष्णोरसस्य वाजिनः सुरभिनोमुखाकरतृण्मायिक्षुंशितार्जित दधिक्रावण्णाकारिष्णं जिष्णोरसस्य वाजिनः सुरभिनोमुखाकरतृण्मायिक्षुंशितार्जित ततः शुद्धोदकम् आपोहिष्णोमयो भुवस्तानवूर्जे ददातना ओमहेरणाय चक्षसे यो वस्यवतमोरसस्तस्य भाजेते हनः उषितेरोमातरस्तस्मारङ्गमामवह यस्य क्षयाय जन्मधा ओमापो जनयदाचनः ओं ह्रीं सीता समय श्रीराम पास्यवातरुन्द्राय महा शुद्धोदकेन स्नापयामि शुक्रमसि तेजोसि शुक्रमसि तेजोरसि ज्योतिरसि तेजोसि देव वसो वसो वित्वत्पनः त्वच्चिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः अध्ययेन स्नापयामि ततः शुद्धोदकम् ओमापोहिष्णोमयो भुवस्तानवूर्जे ददातना ओमहेरणाय चक्षसे यो वस्यवतमोरसस्तस्य भाजेते हनः उषितेरोमातरस्तस्मारङ्गमामवह यस्य क्षयाय जन्मधा ओमापो जनयदाचनः ओं ह्रीं सीता समय श्रीराम पास्यवातरुन्द्राय शुद्धोदकेन मधुवातरुतायते मधुक्षरं ते सिन्धवः मादीर्घः सन्नो वीर्ण सन्तोषधिः मुदनक्तः मुतोषसि मतमत्वाद्युगं रजः मधुदौर्यस्तनः मधुमानो वनस्पतिर्मधुमागमस्तु सूर्यः माद्वीर्घावो भवन्तु नः मधुना स्नापयामि मधुवातरुतायते मधुक्षरं दय सिन्धवः मादीर्नः सन्तोषधिः मुधुनक्तः मतोषसि मतुमत्वहाद्युगं रजः मधुदौर्यस्तुनः पिता मधुमान्नो वनस्पतिर्मधुमागमस्तु सूर्यः माद्वीर्गावो भवन्तु नः ओं ह्रीं सीता समय श्रीराम पास्यवातरुन्द्राय श्रीहनुमते नमः मधुना स्नापयामि स्वादुः पवस्य दिव्याय जन्मने स्वादुरिन्द्राय सुहवीतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमां पदाभ्यां शर्करया स्नापयामि
स्वादुः पवस्य दिव्याय जन्मने स्वादुरिन्द्राय सुहवीतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे ततः शुद्धोदकम् ओम आपोहिष्णोमयो भुवस्तानभूजे ददातना वो महेरणाय चक्षसे यो वस्युतमोरसस्तस्य भाजयते हनः उषितेरवमातरस्तस्मारङ्गमामवः यस्य क्षयाय जन्मधा ओमापो जनयदाचनः ओं ह्रीं सीता समय श्रीरामपास्यवा दुरन्द्राय शुद्धोदकेन स्नपयामि। ओम याः फलीनीर्यफला पुष्पया च पुष्पिणिः प्रसूतस्तानं चत्वकं हसः फलोदकेन स्नपयामि। ओम याः फलीनीर्यफला पुष्पया च पुष्पिणिः प्रसूतस्तानं चत्वकं हसः फलोदकेन स्नपयामि। ततः शुद्धोदकम् ओम आपोहिष्णोमयो भुवस्तानभूजे ददातना वो महेरणाय चक्षसे यो वस्युवतमोरसस्तस्य भाजेते हनः उषितेरवमातरस्तस्मारङ्गमामवः यस्य क्षयाय जन्मधा ओमापो जनयदाचनः ओं ह्रीं सीता समय श्रीरामपास्यवा दुरन्दराय